सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय इति श्रीमद्भागवतमहापुराणं सप्तमस्कन्धः अथ द्वितीयोऽध्यायः। नारद उवाच भ्रातर्येवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपुराजन् पर्यतप्यदृशा शुचाम् आगच्छेदं मृषा घूर्णः सन्दष्टदशनच्छदः कोपोज्ज्वलद्भ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरं कराळदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत् भो भो दानवदैतेया द्विमूर्तन्त्रेक्षशम्बर शतबाहो हयग्रीव नमुचे पाकयिल्वल विप्रचित्ते मम वचः पुलो मन्शकुनादयः शृणुतानन्तरं सर्वे क्रियतामाशुमाचिरं सपत्नैर्घादितः क्षुद्रैः भ्राता मे दयितः सुहृत् पार्ष्णिग्राहेण हरिणा समेनाप्युपधावनैः तस्य त्यक्तस्वभावस्य गृणीर्मायावनौकसः भजन्तं भजमानस्य बालस्येवास्तिरात्मनः मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यतः तस्मिन् कूडे हिते नष्टे कृत्तमूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणादिवौगसः तावध्यातभुवं यूयं विप्रक्षत्र समेधितां सूदयध्वं तपोयज्ञः वाध्याय व्रतधानिनः विष्णोर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षि पितृभूतानां धर्मस्य च परायणं यत्र यत्र द्विजा कावो वेदा वर्णाश्रमाः क्रियाः तं तं जनपदं यात सन्दीपयत वृश्चत इति ते भर्तृनिर्देशम् आदाय शिरसा धृताः तथा प्रजानां कदनं विददुः कदनप्रियाः पुरग्रामव्रजोद्यान क्षेत्रारामाश्रमाकरान् केटकर्वटकोशांश्च ददहुः पत्तनानि च केचित् कनित्रैर्बिबितुः सेतुप्राकारगोपुरान् आजीव्यांश्चिच्चिधुर्वृक्षान् केचित् परशुपानयः प्रादहन् शरणान्यन्ये प्रजानां ज्वलितोल्मुखैः एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः दिवं देवाः परित्यज्य भुवि चेरुरलक्षिताः हिरण्यकशिपुर्भ्रातुः सम्परेतस्य दुःखितः कृत्वा कठोदकादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनिं शम्बरं दृष्टं भूतसन्तापनं मृकं कालनाभं महानाभं हरिश्मश्रुं मदोत्कचं तन्मातरं वृषाभानुं दितिं च जननीं गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बाम्बहे वधुः पुत्रा वीरं मार्हत शोचितुं रिपोरभिमुखे श्लाघ्यः शूराणां वदयीप्सितः भूतानां इह संवासः प्रपायाम् इव सुव्रते दैवेनैकत्र नीतानाम् उन्नीतानां स्वकर्मभिः नित्य आत्मा व्ययः शुद्धः सर्वगः सर्ववित्परः धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यदाम्बसा प्रचलता तरवोऽपि चला इव
चक्षुषा भ्राम्यमानेन दृश्यते चलतीव भूः एवं गुणैर्भ्राम्यमाने मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे यलिङ्गो लिङ्गवान् इव एष आत्मविपर्यासो यलिङ्गे लिङ्गभावना एष प्रिया प्रियैर्योगो वियोगः कर्म संसृतिः संभवश्च विनाशश्च शोकश्च विविधस्मृतः अविवेकश्च चिन्ता च विवेकां स्मृतिरेव च अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधथ उशीनरेष्वबुद्राजा सुयज्ञ इति विश्रुतः सपत्नैर्निहतो युद्धे ज्ञातयस्तम् उपासत विशीर्णरत्नकवचं विभ्रष्टाभरणसृजं शरनिर्भिन्नहृदयं शयानम् असृगाविलं प्रकीर्णकेशं ध्वस्ताक्षं रभसा दष्टदच्छधं रजः कुण्ठमुखाम्बोजं चिन्नायुधभुजं मृधे उशीनरेन्द्रं विधिना तथा कृतं पतिं महिष्य प्रसमीक्ष्य दुःखिताः हतास्मनाधेति करैरुरो भृशम् ग्नन्त्यो मुहुस्तत्पदयोरुपापतन् रुधत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्यश्रैर्कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणाशुचं नृणां सृजन्त्याक्रन्दनया विलेपिरे अगो विदात्रा करुणेन नः प्रभो भवान् प्रणीतो दृगगोचरां दशाम् उशीनराणामसि वृत्तिदः पुरा कृतोऽधुना येन शुचां विवर्धनः त्वया कृतज्ञेन वयं महीपते कथं विना स्याम सुहृत्तमेन ते तत्रानुयानं तव वीरपादयोः शुश्रूषतीनां दिश यत्र यास्यसि एवं विलपतीनां वै परिगृह्य मृतं पतिम् अनिच्छतीनां निर्हारम् आर्कोस्तं संयवर्तत तत्र प्रेतबन्धूनामाश्रुत्य परिदेवितम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यम उवाच अगो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्रागतस्तत्र कथं मनुष्यं स्वयं सधर्मा अपि शोचन्त्यपार्थम् अहो वयं धन्यतमा यदत्र त्यक्ताः पितृभ्यां न विचिन्तयामः अभक्ष्यमाना अबलावृकादिभिः स रक्षिता रक्षति यो हि गर्भे स इच्छयेष सृजतीदमव्ययो य एव रक्षत्यवलुम्पते च यः तस्या बला क्रीडनमाहुरीषितुः चराचरं निग्रहसङ्ग्रहे प्रभुः पतिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहतं विनश्यति जीवत्यनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति भूतानि तैस्तैर्निजयोनि कर्मभिः भवन्ति कालेन भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितः तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भौतिकमीयते गृहं यतोदकैः पार्थिवतैजसैर्जनः कालेन जातो विकृतो विनश्यति यथा नलो दारुषु भिन्नयीयते यथा निलो देहगतः पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञो नन्वयं शेते मूढाय मनुषोचत यः श्रोतायोऽनुवक्तेः स न दृश्यते कर्हिचित्
न श्रोतानानुवक्तायं मुख्योऽप्यत्र महानसुः यस्विहेन्द्रियवानात्मा स चान्यः प्राणदेहयोः भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभुः भजत्युत्सृजति ह्यन्यः तच्चापि स्वेन तेजसा यावल्लिङ्गान्वितो ह्यात्मा तावत् कर्म निबन्धनं ततो विपर्ययः क्लेशो मायायोगोऽनुवर्तते वितताभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथस्वप्नः सर्वमैन्द्रियकं मृषा अत नित्यमनित्यं वा नेह शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावशोचताम् इति लुब्धको विपिने कश्चित् पक्षिणां निर्मितोऽन्तकः वितत्य जालं विदधे तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयोः कुलिङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जत शिचस्तन्यां महिषी कालयन्त्रिता कुलिङ्गस्तां तथा पन्नां निरीक्ष्य वृषदुःखितः स्नेहादकल्पः कृपणः कृपणां पर्यदेवयत् आगो अकरुणो देवः स्त्रिया करुणया विभुः कृपणं मानुषोचन्त्या दीनया किं करिष्यति कामं नयतु मां देवः किमर्थेनात्मनो हि मे दीनेन जीवता दुःखम् अनेन विदुरायुषा कथं त्वजातपक्षांस्तान् मातृहीनान् बिभर्म्यहं मन्दभाग्याः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगाधुरमश्रुकण्ठं स एव तं शाकुनिकशरेण विव्याधकालप्रयितो विलीनः एवं यूयमपश्यन्त्य आत्मापायमबुद्धयः नैनं प्राप्स्यत शोचन्त्यः पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मेनिरे सर्वम् अनित्यम् अयोतोतितं यमयेतदुभाग्याया तत्रैवान्तरधीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकं ततः शोचनमायूयं परं चात्मानम् एव च कात्मा कः परो वात्र स्वीयः प्राप्य एव वा स्वपराभिनिवेशेन विना ज्ञानेन देहिनाम् नारद उवाच इति दैत्यपतेर्वाक्यं दितिराकर्ण्यसस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे दितिशोकापनयनं नाम द्वितीयोऽध्यायः। ॐ नमो भगवते वासुदेवाय।